राजा राजा इव। प्लवङ्गदेशस्य महाराजः कदाचित् स्नानसमये पादस्खलनेन पतितवान्। पादस्य वेदना जाता। पादं चालयितुम् अपि न शक्तवान् सः। भटाः धावन्तः गत्वा आस्थानवैद्यम् आहूतवन्तः। आस्थानवैद्यः झटिति आगत्य मूलिकानां पेषणं कृत्वा रसेन लेपयित्वा राजानम् उक्तवान्, सप्ताहद्वयं यावत् पादः न चालनीयः, सम्पूर्णतया विश्रान्तिः स्वीकरणीया इति। अतः महाराजः मन्त्रिणम् आहूय उक्तवान्, मन्त्रिवर्य, मम परतया राजकार्याणि भवान् एव पश्यतु। मुख्यविषये अपि भवता एव निर्णयः स्वीकरणीयः इति। सप्ताहं यावत् मन्त्री राज्यपालनं कृतवान्। राज्ये यदा महाराजः पालयति स्म तदा यथा परिस्थितिः आसीत् अधुनापि तथैव परिस्थितिः अस्ति। किमपि परिवर्तनमेव न दृश्यते स्म। अनेन अहङ्कारिणः मन्त्रिणः अहङ्कारः इतोपि प्रवृद्धः। अहम् उत्तमतया राज्यपालनं कुर्वन् अस्मि। इतः पूर्वम् अपि राज्ञः मार्गदर्शनम् अहमेव कृतवान् आसम् खलु। महाराजः केवलम् उत्सवमूर्तिः इव अस्ति। अतः एव राज्यं यथा पूर्वमस्ति इति चिन्तयन् मन्त्री सर्वाधिकारी इव व्यवहारम् आरब्धवान्। एकदा नगरे कर्मकराणां षष्ट्याधिककुटीराः अग्निस्पर्शेन भस्मीभूताः जाताः। शताधिकाः जनाः निराश्रिताः अभवन्। एतां वार्तां श्रुत्वा मन्त्री झटिति तत् स्थलं गत्वा कुटीरान् पुनः निर्माय दास्यामि इति तान् उक्तवान्। अनन्तरं सप्ताहनिमित्तं यावत् आवश्यकं तावत् आहारधान्यादिकं निःशुल्कं दापितवान्। एतावत्या व्यवस्थया अपि कर्मकरेषु सन्तृप्तिः न दृष्टा मन्त्रिणा। अतः सः कर्मकरान् पृष्टवान्, वदन्तु भवन्तः, इतोपि कीदृशं साहाय्यम् अपेक्ष्यते इति। मन्त्रिवर्य, कृपया एकवारं महाराजस्य दर्शनं कारयतु। एतस्मिन् कष्टमये काले राज्ञः सहानुभूतिः अपेक्ष्यते अस्माभिः। कष्टेभ्यः अस्मान् रक्षतः महाराजस्य दर्शनम् एकवारं करणीयम् इति अस्माकं सर्वेषां महती इच्छा अस्ति इति ते सर्वे मन्त्रिणं प्रार्थितवन्तः। तत् श्रुत्वा मन्त्री आश्चर्यचकितः। अग्रे किं करणीयम् इति चिन्तयन् आसीत् सः। तावती काले महाराजः स्वयं रथम् आरुह्य तत्र आगतवान्। कर्मकराणां म्लानानि वदनानि महाराजस्य दर्शनेन विकसितानि। ते सर्वे महाराजं भक्त्या नमस्कृतवन्तः। महाराजः परितः स्थितं स्थलम् अवलोक्य, भवतां सर्वेषां गृहाणि यज्ञेश्वरस्य आहुतयः अभवन् इति वार्ता इदानीमेव मया ज्ञाता। भवन्तः सर्वे कुशलिनः खलु इति विचारितवान्। सर्वे महाराजम् आवृत्य स्वकीयानि कष्टानि निवेद्य महाराजस्य आरोग्यविषये अपि विचारितवन्तः। महाराजः सर्वेषां सान्त्वनं कृत्वा, भवद्भ्यः नूतनतया गृहाणि निर्माय दास्यामि इति आश्वासनम् अपि दत्त्वा ततः प्रतिगतवान्। एतत् सर्वं दृष्ट्वा मन्त्री गृहं गत्वा दीर्घकालं चिन्तितवान्। एवं चिन्तयता मन्त्रिणा एकः विषयः ज्ञातः यत् प्रजाः सर्वे महाराजः सुखेन भवेत् इति चिन्तयन्ति, अपि च तस्य राज्यपालने सुखेन जीवितुं शक्यते इति तेषां विश्वासः। तेषां दृष्ट्या मन्त्रिणम् अपि अविहाय सर्वे राजाज्ञापालकाः सेवकाः एव। दोषः क्रियते चेत् राजा दण्ड्यति,
आपत्काले रक्षणं च करोति इति तेषां दृढः विश्वासः अस्ति। एतेन विचारेण एव ते एकीकृताः। अतः राज्ये सुखं शान्तिः च अस्ति इति। एतत् सत्यं ज्ञात्वा मन्त्री ततः परं महाराजस्य आप्तः सन् अहङ्कारं त्यक्त्वा राज्यपालने उत्तमसहायकः सन् कार्यं कृतवान्। कथा समाप्ता।